श्रीलक्ष्मीनारायण स्तोत्रम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतं चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां
क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभते मृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभते मृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं
दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां
नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभते मृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तम् शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभते मृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं
मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां
नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं
पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां
दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं
शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी। नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम्। चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी। नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां
नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं
वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी
नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे
विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा सलभतेऽमृतम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मकुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्याब्दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां
भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्धोत्तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रेद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम्।